सुवर्जनः पवित्रेण विचर्षणिः यः पोता स पुनातु मा पुनन्तु मा देवजनाः पुनन्तु मनवो धिया पुनन्तु विश्व आयवः जातवेदः पवित्रवत् पवित्रेण पुनाहि मा शुक्रेण देवदीद्यत् अग्ने क्रत्वा क्रतु गुम्रनो यत्ते पवित्रमर्चिषि अग्ने विततमन्तरा ब्रह्मतेन पुनीमहे उभाभ्याम् देवसवितः पवित्रेण समेन च इदम् ब्रह्म पुनीमहे वैश्वदेवी पुनते देव्यागात् यस्यै पक्वेस्तनुवो वीतपृष्ठाः तया वदन्तः सथमाद्येषु वयज्ञस्यामपतयोरयेणाम् वैश्वानरो रश्मिभिर्मा पुनातो वातः प्राणेन शिरोमयो भूः द्यावा पृथिवी शापयोभिः ऋतावरी यज्ञये मा पुनीता बृहद्भिः सवितस्त्रिभिः परिशिष्टैर्देवमन्मभिः अग्ने दक्षैः पुनाहि मा येन देवा अपुनता येनापो दिव्यङ्गशः येन दिव्येन ब्रह्मणा इदम् ब्रह्म पुनेमहे यः पावमानीरध्येति ऋषिभिः सम्भृतगम् रसम् सर्वगम् सपूतमश्नाति स्वदितम् मातरिष्वना पावमानीर्यो अध्येति ऋषिभिः सम्भृतगम् रसम् तस्मै सरस्वती दुहे क्षीरकम् सर्पिर्मधूदकम् पावमाने स्वस्तयनेः सुदुभाहि पयस्वतीः ऋषिभिः सम्भृतो रसः ब्राह्मणेष्वमृतगम् हितम् पावमानेर्दिशन्तु नः इमल्लोकमथो अमुम् कामान् समर्थयन्तु नः देवीर्देवैः समाभृताः पावमाने स्वस्तयनेः सुदुभाहिभिर्दश्च्युतः ऋषिभिः सम्भृतो रसः ब्राह्मणेष्वमृतगम् हितम् येन देवाः पवित्रेण आत्मानम् पुनते सदा तेन सहस्रधारेण पावमान्यः पुनन्तु मा प्राजापत्यम् पवित्रम् शतोद्यामगम् हिरण्मयम् तेन ब्रह्मविदो भयम् भूतम् ब्रह्म पुनेमहे इन्द्रस्वनीते सह वा पुनातो सोमः स्वस्त्या वरुणः समीच्य यमो राजा प्रवरुणाभिः पुनातु मा जातवेदामोर्जयन्त्या पुनातो भूर्भुवः सुवः तच्छंयोरावृणीमहे गातुम् यज्ञाय गातुम् यज्ञपतये दैवे स्वस्तिरस्तु नः स्वस्तिर्मानुषेभ्यः ऊर्ध्वञ्जिगातु भेषजम् षण्णो अस्तु द्विपदे षञ्चतुष्पदे ॐ शान्तिः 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 मे वर्चोदा वर्चस भवस्व यानाय मे वर्चोदा वर्चस भवस्व उदानाय मे वर्चोदा वर्चस भवस्व वाच मे वर्चोदा वर्चस भवस्व क्रतो दक्षाभ्यां मे वर्चोदा वर्चस भवस्व श्रोत्राय मे वर्चोदा वर्चस भवस्व चक्षुर्भ्यां मे वर्चोदसो वर्चस भवेद्धाम् आत्मने मे वर्चोदा वर्चस भवस्वायुषे मे वर्चोदा
वर्चसे भवस्व श्रोत्राय मे वर्चोदा वर्चसे भवस्व चक्षुर्भ्यां मे वर्चोदसो वर्चसे भवेद्धम् आत्मने मे वर्चोदा वर्चसे भवस्वौजसे मे वर्चोदा वर्चसे भवस्वायुषे मे वर्चोदा वर्चसे भवस्व विश्वाभ्यो मे प्रजाभ्यो वर्चोदसो वर्चसे भवेद्धम् कोऽसि कतमोऽसि कस्यासि को नामासि यस्य ते नामामन्मह्यं त्वा सोमेनाते द्रपामा भूर्भुवस्वस्व प्रजया भूयासम् सुवीरो वीरे सुपोषः पोषेः उदोत्यञ्जातवेदसं देवं वाहन्ति केतवाः दृशे विश्वाय सूर्यम् चित्रं देवानामुदगादने कञ्चक्षुर्मित्रस्य वरुणस्याग्नेः अप्राद्या वा पृथिवी अन्तरिक्षज्ञसूर्य आत्मा जगतस्तस्तुषश्च अग्नेनय सुपथाराय अस्मान् विश्वानि देववयुनानि विद्वान् योऽध्यस्मज्जोहुराणमेनो भूयिष्ठान्ते नम उक्तिं विधेमा अयन्ना अग्निर्वरे वस्कृणोत्वयं रथः पुरगेत्वप्रभिन्दन् अयं वाजाञ्जयतु वाचा साता अयज्ञशत्रूञ्जयतु जरघृषाणः स्वाहा रूपेण वो रूपमभ्यागां तुथो वो विश्ववेदा विभजतो ऋतस्य पथा प्रेतचन्द्रदक्षिणाः विश्वः पश्यव्यन्तरिक्षं वेदस्व सदस्यैः ब्राह्मणमद्य वेदेय पितृमन्तं पैत्रमत्यमृषेमार् यज्ञसुधातो दक्षिणम् अस्मद्रादादेवत्रा गच्छ प्रदातारमावेश अग्नयः त्वामह्यं वरुणो ददातु सोऽमृतत्वमस्यात् आयुर्दात्र धिमयो मह्यं प्रतिगृहेत्रे रुद्राय त्वामह्यं वरुणो ददातु सोऽमृतत्वमस्यात् प्राणोदात्रये धिमयो मह्यं प्रतिगृहेत्रे त्वग्धात्रये धिमयो मह्यं प्रतिगृहेत्रे यमाय त्वामह्यं वरुणो ददातु सोऽमृतत्वमस्यात् त्वग्धात्रये धिमयो मह्यं प्रतिगृहेत्रे यमाय त्वामह्यं वरुणो ददातु सोऽमृतत्वमस्यात् वयोः दात्रये धिमयो मह्यं प्रतिगृहेत्रे को दात् कस्मादात् कामोः दात् कामाय दात् कामोः दाता कामः प्रतिगृहेता कामेतत्ते तव कामशता भो न जामहे समिन्द्रनो मनसाने गोभिः सज्ञसूर्यभर्मघवन् सज्ञस्वस्त्या
संब्रह्मणा देवकृतं यदस्ति संदेवानाग सोमतो यज्ञियानां संवर्चसा पयसा सन्तनोभिरगं महिमनसा सग्शिवेन पष्टासु दत्रो विदधातुरायो नो मार्ष्टुतन्वो यद्विलिष्टम् धातारातिस्सा विदधञ्जोषन्दां प्रजापतिर्मधिपा देवो अग्नेः त्वष्टा विष्णुः प्रजया सज्ञारुरो यजमानाय द्रविणं दधातु सुगावो देवा सदना अकर्मय जग्मेदग् सवनञ्जुषणाः वरमाना वहमाना हवेज्ञस्मे दत्तवसवो वसोने या आवह उषतो देवदेवाग्रस्तान् प्रेर यस्वे अग्ने सधस्थे जाक्षिवाग्सः पपिवाग्सश्च विश्वेषु घर्मज्ञस्वरातिष्ठतानो वयज्ञहित्वा प्रयति यज्ञ अस्मिन्नग्ने होतारमवृणे महीहा रथगया रथगुता समिष्ठा प्रजानन् यज्ञमुपायाहि विद्वान् देवा गातुवेदो गातुमित्वा गातुमेता मनसस्पत इमं देव यज्ञज्ञ स्वाहा वाते धाः यज्ञं गच्छ यज्ञपादं गच्छ स्वां योनिं गच्छ स्वाहा एषते यज्ञो यज्ञपते सहसोक्तवागः सर्ववीरस्तञ्जोषस्व स्वाहा माहिर्भोर्मा पृदागुः नमस्तादानर्वा प्रेहे घृतस्य कुल्या उपारतस्य पथ्या उपा देवेरापशुद्धा वोद्भग्न स्वपारिविष्टा देवेषु स्वपारिविष्टा वयं पारिविष्टारो भूयास्मः वाचं देशुं धामि प्राणं देशुं धामि चक्षुस्तेषुं धामि श्रोत्रं देशुं धामि नाभिं देशुं धामि मेढ्रं देशुं धामि पायुं देशुं धामि चरित्राग्रस्तेषुं धामि मनस्त आप्यायतां वाक्त आप्यायतां प्राणस्त आप्यायतां चक्षुस्त आप्यायतां श्रोत्रं द आप्यायताम् यत्ते क्रूरं यदा स्थितं तत्त आप्यायता तत्ते निष्ट्यायतां तत्ते शुद्ध्यतो समहोभ्यः ओषधेत्राय स्वस्वधेते मैणग्रहिग्रसेः संपर्हिरं यज्ञं गच्छ यज्ञपादं गच्छ स्वां योनिं गच्छ स्वाहा एष ते यज्ञो यज्ञपते सहसोक्तवागः सर्ववीरस्तञ्जोषस्व स्वाहा
माहिर्भोर्मा प्रदागुः उरुग्हिराजः वरुणश्चकार सूर्याय पन्थामन्वे तव ओ अपदे पादा प्रतिधातवे करुतापवक्ता हृदय विदश्चित् नमो वरुणायाभिष्टेतो वरुणस्य पाशः अग्नेरणे गमप आविवेशापान्नपात् प्रतिरक्षन् सूर्यम् दमे दमे समिधै यक्षग्ने प्रचेते जिह्वा धृतमुच्चारण्यत् स्वाहा समुद्रे ते हृदयमप्सन्तः सन्त्वा विसन्तोषादि ऋतापाः यज्ञस्य त्वा यज्ञपते सोक्तोक्तो नमो वाक्ये वेदेम यत् स्वाहा देवीराप एषवो गर्भस्तज्ञ सुप्रेतज्ञ सुभृतं बिभृताम् देवासोमेषते लोकः परे च वक्षे सञ्चावक्षे अवबृथनि चुम्बुणनि चेरुरसिनि चुम्बुणाम् अवदेवैर्देवकृतमेनो यासि शमवमर्त्यैर्मर्त्याकृतं वरुरावणो देवर्षस्पाहि देवानाग्समिदसि यजतुदशमास्यो गर्भो जरायुणा सह यथायं वायुरेजति यथा समुद्रेजत्येवाय दशमास्यो अस्रज्जरायुणा सह यस्यास्ते यज्ञो गर्भो यस्य योनिर्हिरण्ययी अङ्गान्यह्रोता यस्य तं मात्रा समाजे गमग्गस्वाहा पुरुदस्मा विषोरूप इन्दोरन्तर्माहिमान मानञ्च धीराः एकापदेन्द्विपदेन्द्रपदें चतुष्पदे माष्टापादे भुवनानुप्रथन्ताज्ञस्वाहा मरुतो यस्य हिक्षये पाधा दिवो विमहसः ससो गोपादमो जनाः महेद्योः पृथिवी च न इमै यज्ञं मे मिक्षताम् विप्रतान्न भरेमभिः आजघ्रकलशं मह्यात्वा विसन्तिन्दवः पुनरोर्जानिवर्तस्वसानः सहस्रं दुःक्षोरुधारा पयस्वते पुनर्मावेशताद्रयेः हव्ये काम्य इलेरन्ते चन्द्रे ज्योतिर्दिते सरस्वती महि विश्रोति एताते अग्निये नामानि देवेषो मा सुकृतं ब्रूतात् हरन्तिरिहर मध्यमिह धृतिरिह स्वधृति स्वाहा उपसृजं धरुणं मात्रे धरुणो मातरन्धयन् प्रायस्पोषमश्मासो देधरत् स्वाहा अगन्मज्योतिरमृता अभो मदिवं पृथिव्या अध्यारोहामा अवेदाम देवान् स्वर्ज्योतिः
युवन्तमिन्द्रापर्वता पुरो युधायो न प्रतन्या दपतन्तमिद्धातं वज्रेण तन्तमिद्धातम् दूरे चत्वा यच्छान् सद्गहानै यदि नक्षदस्माकग्न शत्रून् परे सोरविश्वतो धर्मादर्शेष्टविश्वतोः भूर्भुवस्वस्वप्रजा प्रजया भूयासम् सुवीरो वीरे स्वपोषः पोषैः परमेष्ट्यभिधेद प्रजापादर्वाचो व्याहृताय मन्दो अच्छेदः सविता सन्याम् विश्वकर्मा दीक्षायां पूषासो मत्क्रयण्याम् इन्द्रश्च मारुतश्च क्रयायोपधितः असुरः पण्यमानो मित्रकृतः विष्णुशिपिष्ट ओरा आसन्न विष्णुर्नरन्धेश प्रोह्यमाणः सोम आगतो वरुण आसन्द्यामासन्नः अग्निराग्नेन्द्र इन्द्रो हव्यर्धने अथर्वोपावघ्रियमाणो विश्वे देवा अग्नसुषुण्युप्यमानेषु विष्णोराप्रेतपा आप्यायमानो यमसूयमानो विष्णुः सम्भ्रियमाणः वायुः पूयमान शुक्रपोतः शुक्रक्षेरश्रेर्मन्धे सक्तुश्रीः विश्वे देवाश्च मसेषोन्नितो शुरुहोम योद्यतः रुद्रो हूयमानो वातोऽभ्यावृत्तो नृचक्षा प्रतिख्यातो भक्षः पेतः पितरो नारसाद्यमानः सिन्धोरववृथा योद्यतः समुद्रोऽभ्यवह्रियमाणः मानसलिलप्लप्लुतः ययो रोजसास्कभितारजा अग्नस्य वीर्येभिर्विरतमासविष्ठा यापत्येते अप्रातितासहोभिर्विष्णो अगन्वरुण पूर्वहूतौ देवान् दिवामगन् यज्ञस्ततो माद्रवे नमष्टमनुष्यानन्दरिक्षमगन् यज्ञस्ततो माद्रवे नमष्टो पितॄन् पृथिवीमगन् यज्ञस्ततो माद्रवे नमष्टो यञ्च लोकमगन् यज्ञस्ततो मे भद्रमभूत् ओम श्री गुरुभ्यो नमः। ओम इषेत्व अत्वेष इषेत्वोर्ज ऊर्जे त्वेष इषेत्वोर्जे त्वोर्ज ऊर्जे त्व अत्वोर्जे त्व अत्वोर्जे त्व अत्वोर्जे त्व ऊर्जे त्व अत्वोर्ज ऊर्जे त्व वायवो वायवस्त्वोर्ज ऊर्जे त्व वायवः त्व वायवो वायवस्त्वा त्व वायवस्थस्थ वायवस्त्वा त्व वायवस्थ वायवस्थस्थ वायवो वायवस्थ वायवस्थस्थ वायवो वायवस्थोपायव उपायवस्थ वायवो वायवस्थोपायवः स्थोपायव उपायवस्थस्थोपायवस्थस्थोपायवस्थस्थोपायवस्थ उपायवस्थस्थोपायव उपायवस्थ देवो देवस्थोपायव उपायवस्थ देवः उपायव इत्युपायवः
स्थदेवो देवस्थस्थदेवो वो देवस्थस्थदेवो वः देवो वो देवो वः सविता सविता वो देवो वः सविता सविता वो वः सविता प्रसविता वो वः सविता सविता प्रसविता सविता प्रार्पयत्वर्पयतु प्रसविता सविता प्रार्पयतु प्रार्पयत्वर्पयतु प्रार्पयतु श्रेष्ठतमाय श्रेष्ठतमायार्पयतु प्रार्पयतु श्रेष्ठतमाय अर्पयतु श्रेष्ठतमाय श्रेष्ठतमायार्पयत्वर्पयतु श्रेष्ठतमाय कर्मणे कर्मणे श्रेष्ठतमायार्पयत्वर्पयतु श्रेष्ठतमाय कर्मणे श्रेष्ठतमाय कर्मणे कर्मणे श्रेष्ठतमाय श्रेष्ठतमाय कर्मण कर्मणे श्रेष्ठतमाय श्रेष्ठतमाय कर्मण श्रेष्ठतमायेति श्रेष्ठतमाय कर्मण कर्मणे कर्मण आप्यायध्वं प्यायध्वमा कर्मणे कर्मण आप्यायध्वम् आप्यायध्वं प्यायध्वमाप्यायध्वमग्निजा अग्निजाप्यायध्वमाप्यायध्वमग्निजाः प्यायध्वमग्निजा अग्निजाः प्यायध्वं प्यायध्वमग्निजा देवभागं देवभागमग्निजाः प्यायध्वमग्निजा देवभागम् अग्निजा देवभागं देवभागमग्निजा अग्निजा देवभागमूर्जस्वतीरोर्जस्वतीर्देवभागमग्निजा अग्निजा देवभागमूर्जस्वतीः देवभागमूर्जस्वतीरोर्जस्वतीर्देवभागं देवभागमूर्जस्वतीः पयस्वतीः पयस्वतीर्देवभागं देवभागमूर्जस्वतीः पयस्वतीः देवभागमिति देवभागम् ऊर्जस्वतीः पयस्वतीः पयस्वतीरोर्जस्वतीरोर्जस्वतीः पयस्वतीः प्रजापतिः प्रजापतिः पयस्वती रोर्जस्वतीरोर्जस्वतीः पयस्वतीः प्रजापतिः पयस्वतीः प्रजापतिः प्रजापतिः पयस्वतीः पयस्वतीः प्रजापतिरनमीवा अनमीवाः प्रजापतिः पयस्वतीः पयस्वतीः प्रजापतिरनमीवाः प्रजापतिरनमीवा अनमीवाः प्रजापतिः प्रजापतिरनमीवा अयक्ष्मा अयक्ष्मा अनमीवाः प्रजापतिः प्रजापतिरनमीवा अयक्ष्माः प्रजापतिरिति प्रजापतिः अनमीवा अयक्ष्मा अयक्ष्मा अनमीवा अनमीवा अयक्ष्मा मामा यक्ष्मा अनमीवा अनमीवा अयक्ष्मा मा अयक्ष्मा मामा यक्ष्मा अयक्ष्मा मा वो मा यक्ष्मा अयक्ष्मा मा वः मा वो मा वस्तेनस्तेनो वो मा वस्तेनः वस्तेनस्तेनो वो वस्तेन ईशते शतस्तेनो वो वस्तेन ईशता स्तेन ईशते शतस्तेन स्तेन ईशतमामेशतस्तेन स्तेन ईशतमा ईशतमामेशते शतमाघशगं सौघशगं सोमेशते शतमाघशगं सः माघशगं सौघशगं सोमामाघशगं सौ रुद्रस्य रुद्रस्याघशगं सोमामाघशगं सौ रुद्रस्य अघशगं सौ रुद्रस्य रुद्रस्याघशगं सौघशगं सौ रुद्रस्य हेतिर्हेति रुद्रस्याघशगं सौघशगं सौ रुद्रस्य हेतिः अघशगं स इत्यघशगं सः रुद्रस्य हेतिर्हेति रुद्रस्य रुद्रस्य हेतिः परिपरिहेति रुद्रस्य रुद्रस्य हेतिः परि हेतिः परिपरिहेतिर्हेतिः परिवो वः परिहेतिर्हेतिः परिवः परिवो वः परिपरिवो वृणक्तु वृणक्तु वः परिपरिवो वृणक्तु वो वृणक्तु वृणक्तु वो वृणक्तु ध्रुवा ध्रुवा वृणक्तु वो वृणक्तु ध्रुवाः वृणक्तु ध्रुवा ध्रुवा वृणक्तु वृणक्तु ध्रुवा अस्मिन् ध्रुवा वृणक्तु वृणक्तु ध्रुवा अस्मिन् ध्रुवा अस्मिन् ध्रुवा ध्रुवा अस्मिन् गोपतौ गोपतावस्मिन् ध्रुवा ध्रुवा अस्मिन् गोपतौ गोपतावस्मिन् गोपतौ स्यात गोपतावस्मिन् गोपतौ स्यात गोपतौ स्यात गोपतौ स्यात बह्वी स्यात गोपतौ स्यात बह्वीः गोपताविति गोपतौ स्यात बह्वी स्यात बह्वीर्यजमानस्य बह्वी स्यात बह्वीर्यजमानस्य बह्वीर्यजमानस्य पशून् यजमानस्य बह्वीर्यजमानस्य पशून् यजमानस्य पशून् यजमानस्य पशून् पाहि पशून् यजमानस्य पशून् पाहि पशून् पाहि पाहीति पाहि यज्ञस्य घोषद्यज्ञस्य घोषदस्यसि घोषद्यज्ञस्य घोषदस्यसि घोषदस्यसि प्रत्युष्टमसि घोषदसि प्रत्युष्टम्
असि प्रत्युष्टं प्रत्युष्टमस्यसि प्रत्युष्टगं रक्षो रक्षः प्रत्युष्टमस्यसि प्रत्युष्टगं रक्षः प्रत्युष्टगं रक्षो रक्षः प्रत्युष्टं प्रत्युष्टगं रक्षः प्रत्युष्टा रक्षः प्रत्युष्टं प्रत्युष्टगं रक्षः प्रत्युष्टाः प्रत्युष्टमिति प्रति उष्टं रक्षः प्रत्युष्टा रक्षो रक्षः प्रत्युष्टा अरातयो रातयः प्रत्युष्टा रक्षो रक्षः प्रत्युष्टा अरातयः प्रत्युष्टा अरातयो रातयः प्रत्युष्टा अरातयः प्रप्रारातयः प्रत्युष्टा अरातयः प्रत्युष्टा इति प्रति उष्टाः अरातयः प्रप्रारातयो रातयः प्रेयमियं प्रारातयो रातयः प्रेयमियं प्रप्रेयमगादगादियं प्रप्रेयमगात् इयमगादगादियमियमगात् धिषणागादियमियमगाद्धिषणा अगाद्धिषणागादगाद्धिषणा बरिहिर्बरिहिर्धिषणागादगाद्धिषणा बरिहिर्धिषणा बरिहिरच्छाच्छ बरिहिर्धिषणा बरिहिरच्छाच्छ बरिहिरच्छ मनुनाच्छ बरिहिरच्छमनुना अच्छमनुना कृता मनुना कृता मनुना कृता स्वधया कृता मनुना कृता स्वधया कृता स्वधया वितष्टा स्वधया कृता स्वधया वितष्टा स्वधया वितष्टा ते वितष्टा स्वधया वितष्टा ते स्वधयेति स्वाधया वितष्टा ते वितष्टा त आते वितष्टा त आ वितष्टेति वितष्टा त आते त आवहन्ति वहन्त्याते त आवहन्ति वहन्त्यावहन्ति कवयः कवयो वहन्त्यावहन्ति कवयः कवयो वहन्ति कवयः पुरस्तात् कवयो वहन्ति कवयः पुरस्तात् कवयः पुरस्तात् देवेभ्यो पुरस्तात् कवयः पुरस्तात् देवेभ्यः देवेभ्यो पुरस्तात् देवेभ्यो जुष्टं देवेभ्यः पुरस्तात् देवेभ्यो जुष्टं देवेभ्यो जुष्टमिहेह जुष्टं देवेभ्यो जुष्टमिहेह जुष्टमिह बरिहिरिह जुष्टमिह बरिहिः इह बरिहिरिहेह बरिहिरासद आसदे बरिहिरिहेह बरिहिरासदे बरिहिरासदे देवाना आसदे बरिहिरासदे देवाना आसदे देवाना आसदे देवाना परिशूतं देवाना आसदे देवाना परिशूतं आसद इत्या आसदे देवाना परिशूतं देवाना परिशूतमस्यति परिशूतं देवाना परिशूतमसि परिशूतमस्यति परिशूतमसि वर्षवृद्धमसि परिशूतमसि वर्षवृद्धं परिशूतमिति परिसूतम् असि वर्षवृद्धमस्यति वर्षवृद्धमस्यति वर्षवृद्धमसि देवबरिहिरसि वर्षवृद्धमसि देवबरिहिः वर्षवृद्धमिति वर्षावृद्धम् असि देवबरिहिरस्यसि देवबरिहिर्मा देवबरिहिरस्यसि देवबरिहिर्मा मा देवबरिहिर्मा त्वा मा देवबरिहिर्मा त्वा देवबरिहिरिति देवबरिहिः मा त्वा मा त्वान्वगन्वक्त्वा मा त्वान्वक् त्वान्वगन्वक्त्वा त्वान्वङ् मान्वक्त्वा त्वान्वङ् मा अन्वङ् मान्वगन्वङ् मा तिर्यक् मान्वगन्वङ् मा तिर्यक् पर्व तिर्यङ् मा तिर्यक् पर्व तिर्यक् पर्वते ते पर्व तिर्यक् पर्वते ते पर्वते राध्यासकं राध्यासन्ते पर्वते राध्यासम् ते राध्यासकं राध्यासन्ते ते राध्यासमाच्छेत्ता अध्यासन्ते ते राध्यासमाच्छेत्ता अध्यासकं राध्यासमाच्छेत्ता ते आच्छेत्ता
राध्यासगं राध्यासमाच्छेत्ता ते आच्छेत्ता ते त आच्छेत्ताच्छेत्ता ते मात आच्छेत्ताच्छेत्ता ते मा आच्छेत्तेत्या आच्छेत्ता ते माते ते मारिषगं रिषं माते ते मारिषं मारिषगं रिषं मारिषं देव बरिहिर्देव बरिहिरिषं मारिषं देव बरिहिः ऋषं देव बरिहिर्देव बरिहिरिषगं रिषं देव बरिहिः शतबलशगं शतबलशं देव बरिहिरिषगं रिषं देव बरिहिः शतबलशं देव बरिहिः शतबलशगं शतबलशं देव बरिहिर्देव बरिहिः शतबलशं विवि शतबलशं देव बरिहिर्देव बरिहिः शतबलशं वि देव बरिहिरिति देव बरिहिः शतबलशं विवि शतबलशगं शतबलशं विरोह रोहवि शतबलशगं शतबलशं विरोह शतबलशमिति शतबलशं विरोह रोह विविरोह सहस्रबलशाः सहस्रबलशा रोह विविरोह सहस्रबलशाः रोह सहस्रबलशाः सहस्रबलशा रोह रोह सहस्रबलशा विवि सहस्रबलशा रोह रोह सहस्रबलशा वि सहस्रबलशा विवि सहस्रबलशा सहस्रबलशा वि वयं वयं वि सहस्रबलशा सहस्रबलशा वि वयं सहस्रबलशा इति सहस्रबलशाः वि वयं वयं विवि वयगं रुहेम रुहेम वयं विवि वयगं रुहेम वयगं रुहेम रुहेम वयं वयगं रुहेम पृथिव्याः पृथिव्या रुहेम वयं वयगं रुहेम पृथिव्याः रुहेम पृथिव्याः पृथिव्या रुहेम रुहेम पृथिव्याः सम्पृचः सम्पृचः पृथिव्या रुहेम रुहेम पृथिव्याः सम्पृचः पृथिव्याः सम्पृचः सम्पृचः पृथिव्याः पृथिव्याः सम्पृचः पाहि पाहि सम्पृचः पृथिव्याः पृथिव्याः सम्पृचः पाहि सम्पृचः पाहि पाहि सम्पृचः सम्पृचः पाहि सुसम्भृता सुसम्भृता पाहि सम्पृचः सम्पृचः पाहि सुसम्भृता सम्पृच इति सम्पृचः पाहि सुसम्भृता सुसम्भृता पाहि पाहि सुसम्भृता त्वा त्वा सुसम्भृता पाहि पाहि सुसम्भृता त्वा सुसम्भृता त्वा त्वा सुसम्भृता सुसम्भृता त्वा सगं सन्त्वा सुसम्भृता सुसम्भृता त्वा सं सुसम्भृतेति सुसम्भृता त्वासगं सन्त्वा अत्वा सम्भरामि भरामि सन्त्वा अत्वा सम्भरामि सम्भरामि भरामि सगं सम्भराम्यदित्या अदित्यै भरामि सगं सम्भराम्यदित्यै भराम्यदित्या अदित्यै भरामि भराम्यदित्यै रास्ना रास्नादित्यै भरामि भराम्यदित्यै रास्ना अदित्यै रास्ना रास्नादित्या अदित्यै रास्ना आस्यसि रास्नादित्या अदित्यै रास्नासि रास्ना आस्यसि रास्ना रास्नासि इन्द्राण्या इन्द्राण्या असि रास्ना रास्नासि इन्द्राण्यै असीन्द्राण्या इन्द्राण्या अस्यसि इन्द्राण्यै सन्नहनगं सन्नहनमिन्द्राण्या अस्यसि इन्द्राण्यै सन्नहनम् इन्द्राण्यै सन्नहनगं सन्नहनमिन्द्राण्या इन्द्राण्यै सन्नहनं पूषा पूषा सन्नहनमिन्द्राण्या इन्द्राण्यै सन्नहनं पूषा सन्नहनं पूषा पूषा सन्नहनगं सन्नहनं पूषा ते ते पूषा सन्नहनगं सन्नहनं पूषा ते सन्नहनमिति सन्नहनं पूषा ते पूषा पूषा ते ग्रन्थिं ग्रन्थिं ते पूषा पूषा ते ग्रन्थिं ग्रन्थिं ते ग्रन्थिं ग्रथ्नातु ग्रथ्नातु ग्रन्थिं ते ग्रन्थिं ग्रथ्नातु ते ग्रन्थिं ग्रन्थिं ते ग्रन्थिं ग्रथ्नातु ग्रथ्नातु ग्रन्थिं ते ग्रन्थिं ग्रथ्नातु ग्रन्थिं ग्रथ्नातु ग्रथ्नातु ग्रन्थिं ग्रन्थिं ग्रथ्नातु ससग्रथ्नातु ग्रन्थिं ग्रन्थिं ग्रथ्नातु सः ग्रथ्नातु ससग्रथ्नातु ग्रथ्नातु सते सग्रथ्नातु ग्रथ्नातु सते सते ससते मा ते ससते मा ते मा ते मा स्थात् स्थादा मा ते मा स्थात् मास्थात् स्थादा मा स्थादिन्द्रस्येन्द्रस्य स्थादा मा स्थादिन्द्रस्य आस्थात् स्थादा स्थादिन्द्रस्येन्द्रस्य स्थादा स्थादिन्द्रस्य स्थादिन्द्रस्येन्द्रस्य स्थात् स्थादिन्द्रस्य त्वा त्वेन्द्रस्य स्थात् स्थादिन्द्रस्य त्वा इन्द्रस्य त्वा त्वेन्द्रस्येन्द्रस्य त्वा बाहुभ्यां बाहुभ्यां त्वेन्द्रस्येन्द्रस्य त्वा बाहुभ्यां त्वा बाहुभ्यां बाहुभ्यां त्वा त्वा बाहुभ्यामुदुद्बाहुभ्यां त्वा त्वा बाहुभ्यामुत्
बाहुभ्यामुदुद्बाहुभ्याम् बाहुभ्यामुद्यच्छे यच्छ उद्बाहुभ्याम् बाहुभ्यामुद्यच्छे बाहुभ्यामिति बाहुभ्याम् उद्यच्छे यच्छ उदुद्यच्छे बृहस्पतेर्बृहस्पतेर्यच्छ उदुद्यच्छे बृहस्पतेः यच्छे बृहस्पतेर्बृहस्पतेर्यच्छे यच्छे बृहस्पतेर्मूर्ध्ना मूर्ध्ना बृहस्पतेर्यच्छे यच्छे बृहस्पतेर्मूर्ध्ना बृहस्पतेर्मूर्ध्ना मूर्ध्ना बृहस्पतेर्बृहस्पतेर्मूर्ध्ना हरामि हरामि मूर्ध्ना बृहस्पतेर्बृहस्पतेर्मूर्ध्ना हरामि मूर्ध्ना हरामि हरामि मूर्ध्ना मूर्ध्ना हराम्युरुरु हरामि मूर्ध्ना मूर्ध्ना हराम्युरु हराम्युरुरु हरामि हराम्युर्वन्तरिक्षमन्तरिक्षमुरु हरामि हराम्युर्वन्तरिक्षम् उर्वन्तरिक्षमन्तरिक्षमुरु उर्वन्तरिक्षमन्वन्तरिक्षमुरु उर्वन्तरिक्षमनु अन्तरिक्षमन्वन्तरिक्षमन्तरिक्षमन्विहिष्यन्वन्तरिक्षमन्तरिक्षमन्विः अन्विहिष्यन्वन्विः देवङ्गमम् देवङ्गममिष्यन्वन्विः देवङ्गमम् इहि देवङ्गमम् देवङ्गममिहि हि देवङ्गममस्यसि देवङ्गममिहि देवङ्गममसि देवङ्गममस्यसि देवङ्गमम् देवङ्गममसि देवङ्गममिति देवं गमम् असीत्यसि शुन्धध्वन्दैव्याय दैव्याय शुन्धध्वगम् शुन्धध्वन्दैव्याय कर्मणे कर्मणे दैव्याय शुन्धध्वगम् शुन्धध्वन्दैव्याय कर्मणे दैव्याय कर्मणे कर्मणे दैव्याय दैव्याय कर्मणे देवयज्ञायै देवयज्ञायै कर्मणे दैव्याय दैव्याय कर्मणे देवयज्ञायै कर्मणे देवयज्ञायै देवयज्ञायै कर्मणे कर्मणे देवयज्ञायै मातरिश्वनो मातरिश्वनो देवयज्ञायै कर्मणे कर्मणे देवयज्ञायै मातरिश्वनः देवयज्ञायै मातरिश्वनो मातरिश्वनो देवयज्ञायै देवयज्ञायै मातरिश्वनो घर्मो घर्मो मातरिश्वनो देवयज्ञायै देवयज्ञायै मातरिश्वनो घर्मः देवयज्ञाय इति देव यज्ञायै मातरिश्वनो घर्मो घर्मो मातरिश्वनो मातरिश्वनो घर्मोऽस्यति घर्मो मातरिश्वनो मातरिश्वनो घर्मोऽसि घर्मोऽस्यति घर्मो घर्मोऽसिद्यौर्द्यौरसि घर्मो घर्मोऽसिद्यौः असिद्यौर्द्यौरस्य सिद्यौरस्य सिद्यौरस्य सिद्यौरसि द्यौरस्य सिद्यौर्द्यौरसि पृथिवी पृथिव्यसिद्यौर्द्यौरसि पृथिवी असि पृथिवी पृथिव्यस्यसि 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 पृथिव्यसि पृथिव्यस्यसि पृथिवी पृथिव्यसि विश्वधाया विश्वधाया असि पृथिवी पृथिव्यसि विश्वधायाः असि विश्वधाया विश्वधाया अस्यसि विश्वधाया अस्यसि विश्वधाया अस्यसि विश्वधाया असि विश्वधाया अस्यसि विश्वधाया विश्वधाया असि परमेण परमेणासि विश्वधाया विश्वधाया असि परमेण विश्वधाया विश्वधाया अस्यसि विश्वधाया विश्वधाया असि परमेण परमेणासि विश्वधाया विश्वधाया असि परमेण विश्वधाया इति विश्वधायाः असि परमेण परमेण अस्यसि परमेण धाम्ना धाम्ना परमेण अस्यसि परमेण धाम्ना परमेण धाम्ना धाम्ना परमेण परमेण धाम्ना दृगम्भस्व दृगम्भस्व धाम्ना परमेण परमेण धाम्ना दृगम्भस्व धाम्ना दृगम्भस्व दृगम्भस्व धाम्ना धाम्ना दृगम्भस्व मा दृगम्भस्व मा धाम्ना दृगम्भस्व दृगम्भस्व धाम्ना धाम्ना दृगम्भस्व मा दृगम्भस्व धाम्ना धाम्ना दृगम्भस्व मा दृगम्भस्व दृगम्भस्व माह्वा अर्ह्वार्मा दृगम्भस्व दृगम्भस्व माह्वा आहा माह्वा अर्ह्वार् मामाह्वार् पशूनां पशूनागह्वार् मामाह्वार् पशूनां ह्वार् पशूनां पशूनागह्वार् ह्वार् पशूनां पवित्रं पवित्रं पशूनागह्वार् ह्वार् पशूनां पवित्रं पशूनां पवित्रं पवित्रं वसूनां पशूनां पवित्रमस्यसि पवित्रं वसूनां पशूनां पवित्रमसि पवित्रमस्यसि पवित्रं पवित्रमसि शतधारकं शतधारमसि पवित्रं पवित्रमसि शतधारम् असि शतधारकं शतधारमस्यसि शतधारं वसूनां वसूनागं शतधारमस्यसि शतधारं वसूनां शतधारं वसूनां वसूनागं शतधारकं शतधारं वसूनां पवित्रं पवित्रं वसूनागं शतधारकं शतधारं वसूनां पवित्रं
वसूनां पवित्रं पवित्रं वसूनां वसूनां पवित्रमस्यसि पवित्रं वसूनां वसूनां पवित्रमसि पवित्रमस्यति पवित्रं पवित्रमसि सहस्रधारकं सहस्रधारमसि पवित्रं पवित्रमसि सहस्रधारम् असि सहस्रधारकं सहस्रधारमस्यसि सहस्रधारकं हुतो हुतः सहस्रधारमस्यसि सहस्रधारकं हुतः सहस्रधारकं हुतो हुतः सहस्रधारकं सहस्रधारकं हुतस्तोकस्तोको हुतः सहस्रधारकं सहस्रधारकं हुतस्तोकः सहस्रधारमिति सहस्रधारम् हुतस्तोकस्तोको हुतो हुतस्तोको हुतो हुतस्तोको हुतो हुतस्तोको हुतः स्तोको हुतो हुतस्तोकस्तोको हुतो द्रप्सो द्रप्सो हुतस्तोकस्तोको हुतो द्रप्सः हुतो द्रप्सो द्रप्सो हुतो हुतो द्रप्सो अग्नये अग्नये द्रप्सो हुतो हुतो द्रप्सो अग्नये द्रप्सो अग्नये अग्नये द्रप्सो द्रप्सो अग्नये बृहते बृहते अग्नये द्रप्सो द्रप्सो अग्नये बृहते अग्नये बृहते बृहते अग्नये अग्नये बृहते नाकाय नाकाय बृहते अग्नये अग्नये बृहते नाकाय बृहते नाकाय नाकाय बृहते बृहते नाकाय स्वाहा स्वाहा नाकाय बृहते बृहते नाकाय स्वाहा नाकाय स्वाहा स्वाहा नाकाय नाकाय स्वाहा द्यावा पृथिवीभ्याग स्वाहा नाकाय नाकाय स्वाहा द्यावा पृथिवीभ्यां स्वाहा द्यावा पृथिवीभ्याग स्वाहा स्वाहा द्यावा पृथिवीभ्यागं सा द्यावा पृथिवीभ्याग स्वाहा स्वाहा द्यावा पृथिवीभ्यागं सा द्यावा पृथिवीभ्यागं सा द्यावा पृथिवीभ्यागं सा विश्वाजुर्विश्वाजुस्सा द्यावा पृथिवीभ्यागं सा विश्वाजुः द्यावा पृथिवीभ्यामिति द्यावा पृथिवीभ्याम् ॐ ज्ञानं विज्ञानं प्रज्ञानं ज्ञानदभिजानत् संकल्पमानं प्रकल्पमानमुपकल्पमानमुपक्लृप्तं क्लृप्तं श्रेयोऽवसीय आयत्सम्भूतं भूतं चित्रः केतुः प्रभानाभान् सम्भान् ज्योतिष्मागस्तेजस्वानातपग्स्तपन्नभितपन् रोचनो रोचमानः शोभनः शोभमानः कल्याणः అలమేలు మంగ వచ్చెను అలమేలు మంగ ఈ పచ్చల కడియాల పణతి చలంగ వచ్చెను అలమేలు మంగ ఈ పచ్చల కడియాల పణతి చలంగ
వచ్చెను అలమేలు మంగ ఈ పచ్చల కడియాల పణతి చలంగ వచ్చెను అలమేలు మంగ వచ్చెను అలమేలు మంగ చేది విటీలు పూని బంగారు చేది విటీలు పూని శృంగారవతులు వేవేలో రాగా బంగారు చేది విటీలు పూని శృంగారవతులు వేవేలో రాగా రంగైన విల్జామరలు వీవా రంగైన విల్జామరలు వీవా మాంగల్యలీల సొంపగు జవరాలు మాంగల్యలీల సొంపగు జవరాలు వచ్చెను అలమేలు మంగ ఈ పచ్చల కడియాల పణతి చలంగ వచ్చెను అలమేలు మంగ मच्छद्धमच्छदग्निरिन्द्रः धामच्छदिति धामाच्छत् अग्निरिन्द्र इन्द्रोऽग्निरग्निरिन्द्रो ब्रह्मा ब्रह्मेन्द्रोऽग्निरग्निरिन्द्रो ब्रह्मा इंद्रो ब्रह्मा ब्रह्मेन्द्र इंद्रो ब्रह्मा देवो देवो ब्रह्मेन्द्र इंद्रो ब्रह्मा देवः ब्रह्मा देवो देवो ब्रह्मा ब्रह्मा देवो बृहस्पतिर्बृहस्पतिर्देवो ब्रह्मा ब्रह्मा देवो बृहस्पतिः
देवो बृहस्पतिर्बृहस्पतिर्देवो देवो बृहस्पतिः बृहस्पतिरिति बृहस्पतिः सचेतसो विश्वे विश्वे सचेतसः सचेतसो विश्वे देवा देवा विश्वे सचेतसः सचेतसो विश्वे देवाः सचेतस इति सचेतसः विश्वे देवा देवा विश्वे विश्वे देवा यज्ञं यज्ञं देवा विश्वे विश्वे देवा यज्ञं देवा यज्ञं यज्ञं देवा देवा यज्ञं प्रयज्ञं देवा देवा यज्ञं यज्ञं प्रयज्ञं यज्ञं प्रावन्तवन्तु प्रयज्ञं यज्ञं प्रावन्तु प्रावन्तवन्तु प्रप्रावन्तु नोमन्तु प्रप्रावन्तु नः अवन्तु नो वन्तवन्तु न शुभे शुभे नो वन्तवन्तु न शुभे शुभे नो न शुभे शुभ इति शुभे ॐ पूर्णाहुतिमुत्तमां जुहोति सर्वं वै पूर्णाहुतिः सर्वमेवाप्नोति अथो इयं वै पूर्णाहुतिः अस्यामेव प्रतिष्ठति ॐ नारायणाय विद्महे वासुदेवाय धीमहि तन्नो विष्णुः प्रचोदयात् स्वाहा ॐ महादेव्यै च विद्महे विष्णुभद्रै च धीमहि तन्नो लक्ष्मी प्रचोदयात् स्वाहा समुद्रतनया पाहि अलमेल् मंगा सुरपूजित
ननाथो ननाथः सदा वेङ्कटेशं स्मरामि स्मरामि। हरे वेङ्कटेश प्रसीद प्रसीद। प्रियं वेङ्कटेश प्रयच्छ प्रयच्छ।